मित्राणि नमस्कारः। दशमश्रेण्याः मणिका संस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं रचनात्मकं लेखनम् इति विषयं पठामः। अस्य अभ्यासस्य चतुर्थे भागे वयं चित्रं दृष्ट्वा रिक्तस्थानपूरणम् इति विषयं पठामः। मित्राणि, एतत् चित्रं वर्तते। उपरि दत्तं चित्रं दृष्ट्वा मञ्जूषातः पदानि अवचित्य रिक्तस्थानानि पूरयामः। इदं चित्रम् अस्ति। अत्र वृक्षौ बालकः सः क्रीडति, कन्या रज्ज्वा क्रीडति, बालकाः वेगेन धावन्ति, एकं पुष्पभाजनम् अपि अस्ति, महिला धारयति, घासस्य उपरि उपविशतः, समीपे एव एकः अस्ति, जलाशये मीनाः। मञ्जूषायाम् एते शब्दाः सन्ति। तरन्ति, उद्यानस्य, मित्रैः, एका, स्तः, चत्वारः, शाटिकां, कोणे, दम्पती, जलाशयः। अभ्यासार्थं चित्रवर्णने अत्र वाक्यानि दत्तानि। अधुना रिक्तस्थानानि पूरयामः। प्रथमं वाक्यं पश्यामः। इदं चित्रम् अस्ति। चित्रम् अवधानेन पश्यन्तु। चित्रं कस्य अस्ति? चित्रम् उद्यानस्य अस्ति। उद्यानस्य इति पदं मञ्जूषायामपि वर्तते। अतः उद्यानस्य इति पदं मञ्जूषातः अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति, इदं चित्रम् उद्यानस्य अस्ति। अधुना द्वितीयं वाक्यं पश्यामः। अत्र वृक्षौ। अस्मिन् वाक्ये क्रियापदम् अपेक्षितम् अस्ति। चित्रं पश्यन्तु। चित्रे कति वृक्षाः सन्ति? चित्रे वृक्षौ स्तः। स्तः इति क्रियापदं मञ्जूषायामपि वर्तते। अतः स्तः इति क्रियापदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति, अत्र वृक्षौ स्तः। अधुना तृतीयं वाक्यं पश्यामः। बालकः सः क्रीडति। चित्रं पश्यन्तु। बालकः कैः सह क्रीडति? बालकः मित्रैः सह क्रीडति इति। मित्रैः इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः मित्रैः इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति, बालकः मित्रैः सह क्रीडति। अधुना चतुर्थं वाक्यं पश्यामः। कन्या रज्ज्वा क्रीडति। अस्मिन् रिक्तस्थाने संख्यावाची शब्दः अपेक्षितः अस्ति। चित्रं पश्यन्तु। कति कन्याः रज्ज्वा क्रीडन्ति? एका कन्या रज्ज्वा क्रीडति। एका इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः एका इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति, एका कन्या रज्ज्वा क्रीडति। अधुना पञ्चमं वाक्यं पश्यामः। बालकाः वेगेन धावन्ति। अस्मिन् रिक्तस्थाने अपि संख्यावाची शब्दः अपेक्षितः अस्ति। चित्रे पश्यन्तु। कति बालकाः वेगेन धावन्ति? चत्वारः बालकाः वेगेन धावन्ति। चत्वारः इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः चत्वारः इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति, चत्वारः बालकाः वेगेन धावन्ति। अधुना षष्ठं वाक्यं पश्यामः। एकं पुष्पभाजनम् अपि अस्ति। चित्रे पुष्पभाजनं
कुत्र दृश्यते? चित्रे पुष्पभाजनं कोणे दृश्यते। कोणे इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः कोणे इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति कोणे एकं पुष्पभाजनम् अपि अस्ति। अधुना सप्तमं वाक्यं पश्यामः। महिला धारयति। पश्यन्तु, चित्रे एका महिला अपि दृश्यते। महिला कां धारयति? महिला शाटिकां धारयति। शाटिकाम् इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः शाटिकाम् इति पदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति महिला शाटिकां धारयति। अधुना अष्टमं वाक्यं पश्यामः। घासस्य उपरि उपविशतः। चित्रे पश्यन्तु, के घासस्य उपरि उपविशतः? दम्पती घासस्य उपरि उपविशतः। अतः मञ्जूषातः दम्पती इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति दम्पती घासस्य उपरि उपविशतः। अधुना नवमं वाक्यं पश्यामः। समीपे एव एकः अस्ति। उद्याने अन्यत् किमस्ति? उद्याने एकः जलाशयः अस्ति। जलाशयः इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः जलाशयः इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति समीपे एव एकः जलाशयः अस्ति। अधुना अन्तिमं वाक्यं पश्यामः। जलाशये मीनाः। अस्मिन् रिक्तस्थाने क्रियापदम् अपेक्षितम् अस्ति। जलाशये मीनाः किं कुर्वन्ति? जलाशये मीनाः तरन्ति। तरन्ति इति क्रियापदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः तरन्ति इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति जलाशये मीनाः तरन्ति। अधुना द्वितीयं चित्रं पश्यामः। उपरि दत्तं चित्रं दृष्ट्वा मञ्जूषातः पदानि अवचित्य रिक्तस्थानानि पूरयामः। अस्मिन् चित्रे एकः परिवारः वर्णितः। पुस्तकानि सन्ति। प्रकोष्ठे मञ्चस्य समाचारपत्रम् अस्ति। एका बालिका स्वपुस्तकानि स्थापयति। माता स्वसन्ततिं कार्यरतां दृष्ट्वा पुत्रः करोति। मञ्जूषायाम् एते शब्दाः सन्ति। प्रसीदति, दत्तचित्तः, आदर्शः, पितुः, चरणस्पर्शं, कापाटिकायाम् उपरि। अधुना रिक्तस्थानानि पूरयामः। प्रथमं वाक्यं पश्यामः। अस्मिन् चित्रे एकः परिवारः वर्णितः। चित्रे कीदृशः परिवारः वर्णितः अस्ति? चित्रे आदर्शः परिवारः वर्णितः अस्ति। आदर्शः इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः आदर्शः इति पदम् अवचित्य रिक्तस्थानं पूरयामः। अधुना वाक्यं भवति अस्मिन् चित्रे एकः आदर्शः परिवारः वर्णितः। अधुना द्वितीयं वाक्यं पश्यामः। पुस्तकानि सन्ति। चित्रे पुस्तकानि दृश्यन्ते। पुस्तकानि कस्यां सन्ति? पुस्तकानि कापाटिकायां सन्ति। कापाटिकायाम् इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः कापाटिकायाम् इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति कापाटिकायां पुस्तकानि सन्ति। अधुना तृतीयं वाक्यं पश्यामः। प्रकोष्ठे मञ्चस्य समाचारपत्रम् अस्ति।
चित्रे एकं समाचारपत्रम् अपि दृश्यते। समाचारपत्रं कुत्र अस्ति? समाचारपत्रं मञ्चस्य उपरि अस्ति। उपरि इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः उपरि इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति प्रकोष्ठे मञ्चस्य उपरि समाचारपत्रम् अस्ति। अधुना चतुर्थं वाक्यं पश्यामः। एका बालिका स्वपुस्तकानि स्थापयति। चित्रे एका बालिका अस्ति। बालिका स्वपुस्तकानि कुत्र स्थापयति? बालिका स्वपुस्तकानि कापाटिकायां स्थापयति। कापाटिकायाम् इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः कापाटिकायाम् इति पदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति एका बालिका स्वपुस्तकानि कापाटिकायां स्थापयति। अधुना पञ्चमं वाक्यं पश्यामः। माता स्वसन्ततिं कार्यरतां दृष्ट्वा। माता स्वसन्ततिं कार्यरतां दृष्ट्वा किं करोति? माता स्वसन्ततिं कार्यरतां दृष्ट्वा प्रसीदति। प्रसीदति इति पदं मञ्जूषायाम् अपि वर्तते। अतः मञ्जूषातः प्रसीदति इति क्रियापदम् अवचित्य रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति माता स्वसन्ततिं कार्यरतां दृष्ट्वा प्रसीदति। अधुना अन्तिमं वाक्यं पश्यामः। पुत्रः करोति। अस्मिन् चित्रे पुत्रः पितुः चरणस्पर्शं कुर्वन् दृश्यते। मञ्जूषायाम् अपि पितुः चरणस्पर्शम् इति पदद्वयं वर्तते। अतः रिक्तस्थाने पितुः चरणस्पर्शम् इति पदद्वयं पूरयामः। अधुना वाक्यं भवति पुत्रः पितुः चरणस्पर्शं करोति। इदानीं तृतीयं चित्रं पश्यामः। उपरि दत्तं चित्रं दृष्ट्वा मञ्जूषातः पदानि अवचित्य रिक्तस्थानानि पूरयामः। अस्मिन् चित्रे एकः द्रुमः एव। वृक्षाः तु काष्ठकारैः छिन्नाः। अत्र एकः बालकः मात्रा आगतः, भयभीतः च। राजमार्गे धूम्रम् एकं कारयानम् अपि गच्छति। वृक्षाणां संरक्षणेन हि पर्यावरणम्। अत्र मञ्जूषायाम् एतानि पदानि प्रदत्तानि सन्ति। रक्षणीयम्, अन्ये, क्षिपत्, सः, अवशिष्टः, अंकितम्। अधुना रिक्तस्थानानि पूरयामः। प्रथमं वाक्यं पश्यामः। अस्मिन् चित्रे एकः द्रुमः एव। अस्मिन् रिक्तस्थाने क्रियापदम् अपेक्षितम् अस्ति। चित्रे एकः एव द्रुमः अवशिष्टः अस्ति। मञ्जूषायाम् अपि अवशिष्टः इति क्रियापदम् अस्ति। अतः अवशिष्टः इति क्रियापदं रिक्तस्थाने पूरयामः। अधुना वाक्यं भवति अस्मिन् चित्रे एकः द्रुमः एव अवशिष्टः। इदानीं द्वितीयं रिक्तस्थानं पश्यामः। वृक्षाः तु काष्ठकारैः छिन्नाः। चित्रे अन्ये वृक्षाः छिन्नाः दृश्यन्ते। अन्ये इति पदं मञ्जूषायाम् अपि वर्तते। अतः रिक्तस्थाने अन्ये इति पदं पूरयामः। अधुना वाक्यं भवति अन्ये वृक्षाः छिन्नाः सन्ति। तृतीयं वाक्यं पश्यामः। अत्र एकः बालकः मात्रा आगतः, भयभीतः च। चित्रे बालकः मात्रा सह दृश्यते। सः इति पदं मञ्जूषायाम् अपि अस्ति। अतः रिक्तस्थाने सः इति पदं पूरयामः। अधुना वाक्यं भवति अत्र एकः बालकः मात्रा सह आगतः, भयभीतः च।
चतुर्थं वाक्यं पश्यामः। राजमार्गे धूम्रम् एकं कारयानम् अपि गच्छति। चित्रे एकं कारयानं धूम्रं क्षिपत् दृश्यते। क्षिपत् इति पदं मञ्जूषायाम् अपि वर्तते। अतः रिक्तस्थाने क्षिपत् इति पदं पूरयामः। अधुना वाक्यं भवति राजमार्गे धूम्रं क्षिपत् एकं कारयानम् अपि गच्छति। पञ्चमं वाक्यं पश्यामः। वृक्षाणां संरक्षणेन हि पर्यावरणम्। अस्मिन् वाक्ये क्रियापदम् अपेक्षितम् अस्ति। पर्यावरणं रक्षणीयं भवति। रक्षणीयम् इति क्रियापदं मञ्जूषायाम् अपि वर्तते। अतः रिक्तस्थाने रक्षणीयम् इति क्रियापदं पूरयामः। अधुना वाक्यं भवति वृक्षाणां संरक्षणेन हि पर्यावरणं रक्षणीयम्। अग्रिमं चित्रं पश्यामः। उपरि दत्तं चित्रं ध्यानेन दृष्ट्वा अधोदत्तमञ्जूषातः पदानि चित्वा वाक्यानि रचयामः। मञ्जूषायाम् एतानि पदानि सन्ति। दर्दुराः वर्षाऋतोः गृहीत्वा मेघाच्छन्नं धारयति कर्गदनौकाः उपविष्टाः आतपत्रम्। अधुना चित्रं दृष्ट्वा वाक्यानि रचयामः। वयं वाक्यरचनार्थं प्रथमं पदं मञ्जूषातः वर्षाऋतोः इति स्वीकुर्मः। वर्षाऋतोः इत्यत्र अर्थः वर्तते वर्षाऋतुका इति। अस्य वाक्यं भवति आगच्छन्तु वर्षाऋतोः जले क्रीडामः। अधुना चित्रं दृष्ट्वा द्वितीयं वाक्यं रचयामः। वयं वाक्यरचनार्थं द्वितीयं पदं मञ्जूषातः धारयति इति स्वीकुर्मः। धारयति इत्यस्य अर्थः वर्तते धारण कर रहा है इति। अस्य वाक्यं भवति अद्य तु मार्गः अपि नदीरूपं धारयति। अधुना चित्रं दृष्ट्वा तृतीयं वाक्यं रचयामः। वाक्यरचनार्थं तृतीयं पदं मञ्जूषातः दर्दुराः इति स्वीकुर्मः। दर्दुराः इत्यस्य अर्थः वर्तते मेण्ढक् इति। अस्य पदस्य वाक्यं भवति पश्यन्तु अत्र दर्दुराः अपि सन्ति। अधुना चित्रं दृष्ट्वा चतुर्थं वाक्यं रचयामः। वाक्यरचनार्थं चतुर्थं पदं मञ्जूषातः मेघाच्छन्नम् इति स्वीकुर्मः। मेघाच्छन्नम् इत्यस्य अर्थः वर्तते मेघों से ढके हुए को इति। अद्य मेघाच्छन्नम् आकाशं दृष्ट्वा आनन्दः अनुभूयते। अधुना चित्रं दृष्ट्वा पञ्चमं वाक्यं रचयामः। वाक्यरचनार्थं पञ्चमं पदं मञ्जूषातः कर्गदनौकाः इति स्वीकुर्मः। कर्गदनौकाः इत्यस्य अर्थः वर्तते कागज की नौकाएं इति। अस्य पदस्य वाक्यं भवति अस्माकं कर्गदनौकाः जले दोलायमानाः गच्छन्ति। अधुना चित्रं दृष्ट्वा षष्ठं वाक्यं रचयामः। वाक्यरचनार्थं षष्ठं पदं मञ्जूषातः गृहीत्वा इति स्वीकुर्मः। गृहीत्वा इत्यस्य अर्थः वर्तते पकड़कर इति। अस्य पदस्य वाक्यं भवति मित्र भवान् नौकाम् उपरिष्ठात् गृहीत्वा जले चालयतु। अधुना चित्रं दृष्ट्वा सप्तमं वाक्यं रचयामः। वाक्यरचनार्थं सप्तमं पदं मञ्जूषातः उपविष्टाः इति स्वीकुर्मः। उपविष्टाः इत्यस्य अर्थः वर्तते बैठे हैं इति। अस्य पदस्य वाक्यं भवति भवन्तः अत्र उपविष्टाः सन्ति। अधुना चित्रं दृष्ट्वा अन्तिमं वाक्यं रचयामः। वाक्यरचनार्थं अष्टमं पदं मञ्जूषातः आतपत्रम् इति स्वीकुर्मः। आतपत्रम् इत्यस्य अर्थः वर्तते छाता को
इति। अस्य पदस्य वाक्यं भवति अरे सुकन्या अपि आतपत्रं स्वीकृत्य आगता। मित्राणि, अग्रिमं चित्रं पश्यामः। मञ्जूषायाम् एतानि पदानि सन्ति। चित्रे शुकः, अनेके, पक्षिपरिषद्, काकः, मयूरः इति। अधुना चित्रं दृष्ट्वा वाक्यानि रचयामः। वाक्यरचनार्थं मञ्जूषातः चित्रे इति पदं स्वीकुर्मः। चित्रे इत्यस्य अर्थः वर्तते चित्र में इति। अस्य पदस्य वाक्यं भवति चित्रे विशालवृक्षः वर्तते। अधुना चित्रं दृष्ट्वा द्वितीयं वाक्यं रचयामः। वाक्यरचनार्थं मञ्जूषातः अनेके इति पदं स्वीकुर्मः। अनेके इत्यस्य अर्थः वर्तते अनेक इति। अस्य पदस्य वाक्यं भवति अस्मिन् अनेके पक्षिणः निवसन्ति। अधुना चित्रं दृष्ट्वा तृतीयं वाक्यं रचयामः। वाक्यरचनार्थं मञ्जूषातः पक्षिपरिषद् इति पदं स्वीकुर्मः। पक्षिपरिषद् इत्यस्य अर्थः वर्तते पक्षियों की परिषद् इति। अस्य पदस्य वाक्यं भवति एषा पक्षिपरिषद् अस्ति। अधुना चित्रं दृष्ट्वा चतुर्थं वाक्यं रचयामः। वाक्यरचनार्थं मञ्जूषातः शुकः इति पदं स्वीकुर्मः। शुकः इत्यस्य अर्थः वर्तते तोता इति। अस्य पदस्य वाक्यं भवति शुकः मित्रेण सह सम्भाषणं करोति। अधुना चित्रं दृष्ट्वा पञ्चमं वाक्यं रचयामः। वाक्यरचनार्थं मञ्जूषातः काकः इति पदं स्वीकुर्मः। काकः इत्यस्य अर्थः वर्तते कौवा इति। अस्य पदस्य वाक्यं भवति शाखायाम् उपविष्टः काकः द्वितीयं काकं दृष्ट्वा प्रसन्नः भवति। अधुना चित्रं दृष्ट्वा षष्ठं वाक्यं रचयामः। वाक्यरचनार्थं मञ्जूषातः मयूरः इति पदं स्वीकुर्मः। मयूरः इत्यस्य अर्थः वर्तते मोर् इति। अस्य पदस्य वाक्यं भवति विशालवृक्षस्य मूले मयूरः नृत्यति। मित्राणि, रचनात्मकं लेखनम् इत्यस्य चतुर्थः भागः अत्रैव समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।